सप्तदशः परिच्छेदः प्रसादिस्थलान्तर्गतनवविधलिङ्गस्थलप्रसङ्गः अथ प्रसादिस्थलम् अगस्त्य उवाच स्थलानि तानि चोक्तानि तानि चोक्तानि यानि माहेश्वरस्थले यानि माहेश्वरस्थले वदस्वस्थल भेदं मे वदस्वस्थल मे प्रसादिस्थल संश्रितम् श्रीरेणुक उवाच स्थलभेदनवप्रोक्ताः स्थलभेदनवप्रोक्ताः स्थलभेदा नव प्रोक्ताः प्रसादिस्थल कायानुग्रहणम् पूर्वम् कायानुग्रहणम् पूर्वम् इन्द्रियानुग्रहं ततः इन्द्रियानुग्रहं ततः प्राणानुग्रहणं पश्चात् प्राणानुग्रहणं पश्चात् ततः कायार्पितं मतम् ततः कायार्पितं मतम् करणार्पितमाख्यातम् करणार्पितमाख्यातं ततो भावार्पितम् मतम् ततो भावार्पितं मतम् शिष्यस्थलम् ततः प्रोक्तम् शिष्यस्थलम् ततः प्रोक्तम् शुश्रूषास्थलमेव च शुश्रूषाम् च ततः सेव्यस्थलं चैषाम् ततः सेव्यस्थलं चैषाम् क्रमशृणुलक्षणम् क्रमशृणुलक्षणम् अथ कायानुग्रहस्थलम् अनुगृह्णाति यल्लोकान् अनुगृह्णाति यल्लोकान् स्वकायं दर्शयन् स्वकायं स्वकायम् दर्शयन् सौ तस्मादेश समाख्यातः तस्मादेशसमाख्यातः कायानुग्रह यथा शिवो नु गृह्णाति यथा शिवोनुगृह्णाति मूर्तिमाविश्य देहिनः मूर्तिमाविश्य देहिनः तथा योगी शरीरस्थः तथा योगी शरीरस्थः सर्वानुग्राहको भवेत। भवेत् सर्वानुग्राहको भवेत् शिवशरीरयोगेऽपि शिवशरीरयोगेऽपि यथा सङ्गविवर्जितः यथा सङ्गविवर्जितः तथा योगी शरीरस्थो तथा योगी शरीरस्थो निस्सङ्गो वर्तते सदा निस्सङ्गो वर्तते सदा शिवभावनया भावनया युक्तः स्थिरया निर्विकल्पया स्थिरया निर्विकल्पया शिवो भवति निर्धूत शिवो भवति निर्धूत माया परिप्लवः माया परिप्लवः चित्तवृत् शूलीनासु लीनासु शिवे लीनासु शिवे चित्सुखसागरे शिवे चित्सुखसागरे अविद्याकल्पितं वस्तु अविद्याकल्पितं वस्तु नान्यत् पश्यति संयमे नान्यत् पश्यति संयमे नेदं रजतमित्युक्ते ने रजतमित्युक्ते यथाशुक्ते प्रकाशते यथा शुक्तिः प्रकाशते नेदम् जगदिति ज्ञाते नेदम् जगदिति ज्ञाते शिवतत्त्वं प्रकाशते शिवतत्त्वं प्रकाशते यथा स्वप्नकृतं वस्तु यथा स्वप्नकृतं वस्तु प्रबोधेनैव शाम्यति प्रबोधेनैव शाम्यति तथा शिवस्य विज्ञाने शिवस्य विज्ञाने संसारं नैव पश्यति संसारं नैव पश्यति अज्ञानमेव सर्वेषा अज्ञानमेव सर्वेषा संसारभ्रमकारणम् संसारभ्रमकारणम् तन्निवृत्तौ कथं भूयः तन्निवृत्तौ कथं भूयः संसारभ्रमदर्शनम् संसारभ्रमदर्शनम् गलिताहङ्कृतिग्रन्थिः गलिताहङ्कृतिग्रन्थिः क्रीडा कल्पितविग्रहः क्रीडा कल्पितविग्रहः जीवन्मुक्तश्चरेद्योगी जीवन्मुक्तश्चरेद्योगी देहिवन्निरुपाधिकः देहिवन्निरुपाधिकः इति कायानुग्रहस्थलम्